Chapter 18, Sloka 69. न च तस्मान् मनुष्येषु न च तस्मान् मनुष्येषु न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः कश्चिन्मे प्रियकृत्तमः कश्चिन्मे प्रियकृत्तमः न च तस्मान् मनुष्येषु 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 कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् भविता न च मे तस्मात् भविता न च मे तस्मात् अन्यप्रियतरो भुवि अन्यप्रियतरो भुवि अन्यप्रियतरो भुवि भविता न च मे तस्मात् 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 अन्यप्रियतरो भुवि न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यप्रियतरो भुवि. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.